ஸ்ரீ குருபியோ நமஹ அனைவருக்கும் நமஸ்காரம் இப்போது தாமோதர மாதம் நடந்து வருகிறது புண்ணிய மாதங்கள் அதிபுணிய மாதம் தாமோதர மாதம் என்று தாமோதர மாதத்தில் பகவான் ஸ்ரீ கிருஷ்ணருக்கு அஷ்டகம் தீபம் காண்பிப்போர் பல லட்சக்கணக்கான கல்பங்களில் செய்யப்பட்ட பாபங்கள் முழுவதும் மொத்தமாக அடியோடு அழிகின்றன அத்துடன் நிலையான செல்வம் நல்ல குழந்தைகள் புகழ் வெற்றி என அனைத்தும் கொடுக்க வல்லது எல்லா புண்ணிய நதிகளில் நீராடிய பலனையும் யாகங்கள் செய்த பலனையும் கொடுக்கிறது அத்துடன் முன்னோர்களையும் அடைய செய்கிறது என்று பத்ம புராணம் சொல்கிறது இந்த தாமோதர மாதத்தில் அவசியம் சொல்ல வேண்டியது பகவத்கீதை அத்தியாயம் பதினைந்து கேட்பவர் பல ஜென்ம பாபங்களை அடியோடு அடியோடுமாம் மகத்தான பலன் கொடுக்க வல்லது குழந்தைகளின் படிப்பு திருமணம் சந்தான பேரு என எந்த பிரச்சனைகள் தீர வேண்டியும் அதற்கு ஒரு நல்ல முடிவு வேண்டியும் உள்ளோ இந்த தாமோதர மாதத்தில் தினம் விளக்கேற்றி அவரவர் குழந்தைகளுக்காக வேண்டும் வேண்டுதல் யாவும் நிறைவேறும் என்று சொல்லப்படுகிறது நாம் இன்று கீதை அத்தியாயம் பதினைந்து புருஷோத்தம யோகமும் தாமோதர அஷ்டகமும் பாராயணம் செய்யலாம் ஸ்ரீ தாமோதர அஷ்டகம் சச்சிதானந்த லசத் குண்டலம் கோகுலே கோபியா ருத न्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्बोजयुग्मेन सातङ्कनेत्रम् मुहुष्वासकम्पत्रिरेराङ्कण्ठस्थितग्रैव दामोदरं भक् दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषम् निमज्जन्तमाज्ञापयन्तम् तदीये शितज्ञेषु भक्तैर्जितत्वं पुनः शतावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेहं वरेशादपीह इदं ते गोपालबालं सदा मे विरास्तां किमन्यैः इदं ते मुकाम्बोजमत्यन्तनीलैर्वृतं कुन्दलैः स्निग्धरक्तैश्च गोप्या मुकुश्चुम्बितम् बिम्बरक्तादरं मे मनस्याभिरास्तामलं लक्षलाभैः नमो देवदामोदरानन्तविष्णु प्रसीदप्रबो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यातिदीनम्बतानुगृकाणे शमामज्ञ मे द्यक्षि दृश्यः कुबेरात्मजौ बद्धमूर्त्यैव यद्वत्त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकां मे प्रयच्च नमोक्षे गृहो मे स्ति नमस्ते स्तु दाम्नि स्फुर दीप्तिदाम्नि त्वदीयो विश्वस्य दाम्ने नमो राधिकायै त्वदीयप्रियायै नमो नन्त देवाय तुव्यम् नमो नन्त देवाय तुव्यम् इति श्रीपद्मपुराणे श्री दामोदराष्टकं सम्पूर्णम् ॐ श्री परमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेदसवेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि अनुबन्धीनि मनुष्यलोके न रूपमस्येक नातो न चादिर्न च चा सम्प्रतिष्ठा अश्वत्तमेन सुविरूढमूलम् असङ्गशस्त्रेण दृढेण चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा आत्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययम् तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्दाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठाणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः, गृही त्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोतञ्चक्षुस्पर्शनञ्च रसनं च अधिष्ठायमनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढाणानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस् स्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतम् तेजो जगद्भासयते किलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनञ्च वेदैश्च सर्वैरकमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तम् मयानग एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः